ओम श्री गणेशाय नमः। ओम श्री विष्णवे नमः। श्री हरिशरणाष्टकम् ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणे नोपासिता मदमपास्य मया महान्त तीर्थानि चास्ति कधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणे दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणे पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्या तस्मात् त्वमेव शरणं मम शङ्खपाणे दुःखं जराजननजं विविधाश्च रोगाः काकस्वशूकरजनिर्निचये च पातः तस्मात् स्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणे नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलेकवारं तस्मै ददासि निजलोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणे वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणे नोपासिता मदमपास्य मया महान्त तीर्थानि चास्ति कधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणे दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणे पूर्वं कृतानि दुरितानि मया तु यानि
स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्या तस्मात् त्वमेव शरणं मम शङ्खपाणे दुःखं जराजननजं विविधाश्च रोगाः काकस्वशूकरजनिर्निचये च पातः तस्मात् स्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणे नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलेकवारं तस्मै ददासि निजलोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणे वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणे नोपासिता मदमपास्य मया महान्त तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणे दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणे पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्या तस्मात् त्वमेव शरणं मम शङ्खपाणे दुःखं जराजननजं विविधाश्च रोगाः काकस्वशूकरजनिर्निचये च पातः तस्मात् स्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणे नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलेकवारं तस्मै ददासि निजलोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणे वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा
सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणे नोपासिता मदमपास्य मया महान्त तीर्थानि चास्ति कधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणे दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणे पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्या तस्मात् त्वमेव शरणं मम शङ्खपाणे दुःखं जराजननजं विविधाश्च रोगाः काकस्वशूकरजनिर्निचये च पातः तस्मात् स्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणे नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलेकवारं तस्मै ददासि निजलोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणे वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणे नोपासिता मदमपास्य मया महान्त तीर्थानि चास्ति कधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणे दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणे पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्या तस्मात् त्वमेव शरणं मम शङ्खपाणे दुःखं जराजननजं विविधाश्च रोगाः काकस्वशूकरजनिर्निचये च पातः तस्मात् स्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणे नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलेकवारं तस्मै ददासि निजलोकमिति व्रतं ते
तस्मात् त्वमेव शरणं मम शङ्खपाणे वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणे नोपासिता मदमपास्य मया महान्त तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणे दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणे पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्या तस्मात् त्वमेव शरणं मम शङ्खपाणे दुःखं जराजननजं विविधाश्च रोगाः काकस्वशूकरजनिर्निचये च पातः तस्मात् स्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणे नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलेकवारं तस्मै ददासि निजलोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणे वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणे नोपासिता मदमपास्य मया महान्त तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणे दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणे
पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्या तस्मात् त्वमेव शरणं मम शङ्खपाणे दुःखं जरा जननजं विविधाश्च रोगाः काकस्वशूकरजनिर्निचये च पातः तस्मात् स्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणे नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलेकवारं तस्मै ददासि निजलोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणे वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणे नोपासिता मदमपास्य मया महान्त तीर्थानि चास्तिकधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणे दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणे पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्या तस्मात् त्वमेव शरणं मम शङ्खपाणे दुःखं जरा जननजं विविधाश्च रोगाः काकस्वशूकरजनिर्निचये च पातः तस्मात् स्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणे नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति अस्तु किलेकवारं तस्मै ददासि निजलोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणे वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे इति श्रीमद्परमहंसस्वामी ब्रह्मानन्दविरचितं श्रीहरिशरणाष्टकम्।